Hello everyone, we the students of senior KG Jasmine are going to say nice shloka for you. 1, 2, 3, start. Shri Ganeshaya Namaha. नारदवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं षष्ठं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकम् नवं भालचन्द्रं च एकदन्तं तृतीयं शैतानि नामानि त्रिसन्ध्याः पठे नरं न च विद्या भयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनु पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गति जपेन्द्र गणपति स्तोत्रं षड्भिर्मासे फल लभते वंसिरीं न सिद्धिं च लभते नात्र संशया अष्टभो ब्राह्मणेष्ट लिखित्वाय समर्पये विद्या भवे सर्व गणेशाय प्रसादत इति श्री नारद पुराणे संकटनाश गणेश स्तोत्रं संपूर्णम्.